श्रीमद्वाल्मीकीय रामायणे बालकाण्डम् अथ प्रथमः सर्गः। तपस्वाध्याय निरतम् तपस्वी वाग्विदाम्बरम् नारदम् परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। कोऽन्वस्मिन् साम्प्रतम् लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः। चारित्रेण च को युक्तः सर्वभूतेषु को हितः। विद्वान् कः कः समर्थश्च कश्चैकप्रियदर्शनः। आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः। कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे। एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे। महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरम्। श्रुत्वा चैतत्त्रिलोकज्ञो वाल्मीकेर्नारदो वचः। श्रूयतामिति चामन्त्र्य प्रहृष्टो वाक्यमब्रवीत्। बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः। मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः। इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः। नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी। बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः। विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः। महोरस्को महेश्वासो गूढजत्रुररिन्दमः। आजानुबाहुः सुशिराः सुललाटः सुविक्रमः। समः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान्। पीनवक्षा विशालाक्षो लक्ष्मीवान् शुभलक्षणः। धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः। यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान्। प्रजापतिसमः श्रीमान् धाता रिपुनिषूदनः। रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता। रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता। वेदवेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः। सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान्। सर्वलोकप्रियः साधुरदीनात्मा विचक्षणः। सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः। आर्यः सर्वसमश्चैव सदैव प्रियदर्शनः। स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः। समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव। विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः। कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः। धनदेन समस्त्यागे सत्ये धर्म इवापरः। तमेवं गुणसम्पन्नं रामं सत्यपराक्रमम्। ज्येष्ठं ज्येष्ठगुणैर्युक्तं प्रियं दशरथः सुतम्। प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया। यौवराज्येन संयोक्तुमैच्छत्प्रीत्या महीपतिः। तस्याभिषेकसम्भारान् दृष्ट्वा भार्याथ कैकयी। पूर्वं दत्तवरा देवी वरमेन मयाचत। विवासनं च रामस्य भरतस्याभिषेचनम्। स सत्यवचनाद् राजा धर्मपाशेन संयतः। विवासयामास सुतं रामं दशरथः प्रियम्। स जगामवनं वीरः प्रतिज्ञामनुपालयन्। पितुर्वचननिर्देशात् कैकेय्याः प्रियकारणात्। तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजगामः। स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः। भ्रातरं दयितो भ्रातुः सौभ्रात्रमनुदर्शयन्। रामस्य दयिता भार्या नित्यं प्राणसमाहिता। जनकस्य कुले जाता देवमायेव निर्मिता। सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः। सीताप्यनुगता रामं शशिनं रोहिणी यथा। पौरैरनुगतो दूरं पित्रा दशरथेन च। शृङ्गवेरपुरे सूतं गङ्गाकूले व्यसर्जयत्। गुहमासाद्य धर्मात्मा निषादाधिपतिं प्रियम्। गुहेन सहितो रामो लक्ष्मणेन च सीतया। ते वनेन वनं गत्वा नदीस्तीर्त्वा बहूदकाः। चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात्। रम्यमावसथं कृत्वा रममाणा वने त्रयः। देवगन्धर्वसङ्काशास्तत्र ते न्यवसन् सुखम्। चित्रकूटं गते रामे पुत्रशोकातुरस्तदा। राजा दशरथः स्वर्गं जगाम विलपन् सुतम्। गते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्द्विजैः। नियुज्यमानो राज्याय नैच्छद्राज्यम् महाबलः। स जगामवनम् वीरो रामपादप्रसादकः। गत्वा तु स महात्मानम् रामम् सत्यपराक्रमम्। अयाचद्भ्रातरम् राममार्यभावपुरस्कृतः। त्वमेव राजा धर्मज्ञ इति रामम् वचोऽब्रवीत्। रामोऽपि परमोदारः सुमुखः सुमहायशाः। न चैच्छत्पितुरादेशाद्राज्यम् रामो महाबलः। पादुके चास्य राज्याय न्यासम् दत्त्वा पुनः पुनः। निवर्तयामास ततो भरतम् भरताग्रजः। सकाममनवाप्यैव रामपादावुपस्पृशन्। नन्दिग्रामे करोद्राज्यम् रामागमनकाङ्क्षया। गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः। रामस्तु पुनरालक्ष्य नागरस्य जनस्य च। तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः। प्रविश्यतु महारण्यम् रामो राजीवलोचनः। विराधम् राक्षसम् हत्वा शरभङ्गम् ददर्शः। सुतीक्ष्णम् चाप्यगस्त्यम् च अगस्त्यभ्रातरम् तथा। अगस्त्यवचनाच्चैव जग्राहैन्द्रम् शरासनम्। खड्गम् च परमप्रीतस्तूणी चाक्षयसायकौ। वसतस्तस्य रामस्य वने वनचरैः सह। ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसा। स तेषाम् प्रतिशुश्राव राक्षसानाम् तदा वने। प्रतिज्ञातश्च रामेण वधः संयति रक्षसाम्। ऋषीणामग्निकल्पानाम् दण्डकारण्यवासिनाम्। तेन तत्रैव वसता जनस्थाननिवासिनी। विरूपिता शूर्पणखा राक्षसी कामरूपिणी। ततः शूर्पणखा वाक्यादुद्युक्तान् सर्वराक्षसान्। खरम् त्रिशिरसम् चैव दूषणम् चैव राक्षसम्। निजघानरणे रामस्तेषाम् चैव पदानुगान्। वने तस्मिन्निवसता जनस्थाननिवासिनाम्। रक्षसाम् निहतान्यासन् सहस्राणि 14। ततो ज्ञातिवधम् श्रुत्वा रावणः क्रोधमूर्च्छितः। सहायम् वरयामास मारीचम् नाम राक्षसम्। मार्यमाणः सुबहुशो मारीचेन स रावणः। न विरोधो बलवता क्षमो रावण तेन ते। अनादृत्य तु तद्वाक्यम् रावणः कालचोदितः। जगामसः मारीचस्तस्याश्रमपदम् ददा। तेन मायाविना दूरमपवाह्य नृपात्मजौ। जहार भार्याम् रामस्य गृध्रम् हत्वा जटायुषम्। गृध्रम् च निहतम् दृष्ट्वा हृताम् श्रुत्वा च मैथिलीम्। राघवः शोकसन्तप्तो विललापाकुलेन्द्रियः। ततस्तेनैव शोकेन गृध्रम् दग्ध्वा जटायुषम्। मार्गमाणो वने सीताम् राक्षसम् सन्ददर्शः। कबन्धम् नाम रूपेण विकृतम् घोरदर्शनम्। तम् निहत्य महाबाहुर्ददाह स्वर्गतश्च सः। स चास्य कथयामास शबरीम् धर्मचारिणीम्। श्रमणाम् धर्मनिपुणामभिगच्छेति राघव। सोऽभ्यगच्छन्महातेजाः शबरीम् शत्रुसूदनः। शबर्या पूजितः सम्यग्रामो दशरथात्मजः। पम्पातीरे हनुमता सङ्गतो वानरेणः। हनुमद्वचनाच्चैव सुग्रीवेण समागतः। सुग्रीवाय च तत्सर्वम् शंसद्रामो महाबलः। आदितस्तद्यथा वृत्तम् सीतायाश्च विशेषतः। सुग्रीवश्चापि तत्सर्वम् श्रुत्वा रामस्य वानरः। चकारसख्यम् रामेण प्रीतश्चैवाग्निसाक्षिकम्। ततो वानरराजेन वैरानुकथनम् प्रति रामायावेदितम् सर्वम् प्रणयाद्दुःखितेन च। प्रतिज्ञातम् च रामेण तदा वालिवधम् प्रति। वालिनश्च बलम् तत्र कथयामास वानरः। सुग्रीवः शङ्कितश्चासीन्नित्यम् वीर्येण राघवे। राघवप्रत्ययार्थम् तु दुन्दुभेः कायमुत्तमम्। दर्शयामास सुग्रीवो महापर्वतसन्निभम्। उत्स्मयित्वा महाबाहुः प्रेक्ष्य चास्थि महाबलः। पादाङ्गुष्ठेन चिक्षेप सम्पूर्णम् दशयोजनम्। बिभेद च पुनस्तालान् सप्तैकेन महेषुणा। गिरिम् रसातलम् चैव जनयन् प्रत्ययम् तदा। ततः प्रीतमनास्तेन विश्वस्तः स महाकपिः। किष्किन्धाम् रामसहितो जगाम च गुहाम् तदा। ततो गर्जद्धरिवरः सुग्रीवो हेमपिङ्गलः। तेन नादेन महता निर्जगाम हरीश्वरः। अनुमान्य तदा ताराम् सुग्रीवेण समागतः। निजघान च तत्रैनम् शरेणैकेन राघवः। ततः सुग्रीववचनाद्धत्वा वालिनमाहवे। सुग्रीवमेव तद्राज्ये राघवः प्रत्यपादयत्। स च सर्वान् समानीय वानरान् वानरर्षभः। दिशः प्रस्थापयामास दिदृक्षुर्जनकात्मजा। ततो गृध्रस्य वचनात् सम्पातेर्हनुमान् बली। शतयोजनविस्तीर्णम् पुप्लुवे लवणार्णवम्। तत्र लङ्काम् समासाद्य पुरीम् रावणपालिताम्। ददर्श सीताम् ध्यायन्तीमशोकवनिकाम् गताम्। निवेदयित्वाभिज्ञानम् प्रवृत्तिम् विनिवेद्य च। समाश्वास्य च वैदेहीम् मर्दयामास तोरणम्। पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रिसुतानपि। शूरमक्षम् च निष्पिष्य ग्रहणम् समुपागमत्। अस्त्रेणोन्मुक्तमात्मानम् ज्ञात्वा पैतामहाद्वरात्। मर्षयन् राक्षसान् वीरो यन्त्रिणस्तान् यदृच्छया। ततो दग्ध्वा पुरीम् लङ्कामृते सीताम् च मैथिलीम्। रामाय प्रियमाख्यातुम् पुनरायान्महाकपिः। सोऽभिगम्य महात्मानम् कृत्वा रामम् प्रदक्षिणम्। न्यवेदयदमेयात्मा दृष्टा सीतेति तत्त्वतः। ततः सुग्रीवसहितो गत्वा तीरम् महोदधे। समुद्रम् क्षोभयामास शरैरादित्यसन्निभैः। दर्शयामास चात्मानम् समुद्रः सरिताम् पतिः। समुद्रवचनाच्चैव नलम् सेतुमकारयत्। तेन गत्वा पुरीम् लङ्काम् हत्वा रावणमाहवे। रामः सीतामनुप्राप्य पराम् व्रीडामुपागमत्। तामुवाच ततो रामः परुषम् जनसंसदि। अमृष्यमाणा सा सीता विवेशज्वलनम् सती। ततोऽग्निवचनात् सीता ज्ञात्वा विगतकल्मषाम्। कर्मणा तेन महता त्रैलोक्यम् सचराचरम्। सदेव ऋषिगणम् तुष्टम् राघवस्य महात्मनः। बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः। अभिषिच्य च लङ्कायाम् राक्षसेन्द्रम् विभीषणम्। कृतकृत्यस्तदा रामो विज्वरः प्रममोदः। देवताभ्यो वरम् प्राप्य समुत्थाप्य च वानरान्। अयोध्याम् प्रस्थितो रामः पुष्पकेण सुहृद्वृतः। भरद्वाजाश्रमम् गत्वा रामः सत्यपराक्रमः। भरतस्यान्तिके रामो हनूमन्तम् व्यसर्जयत्। पुनराख्यायिकाम् जल्पन् सुग्रीवसहितस्तदा। पुष्पकम् तत्समारुह्य नन्दिग्रामम् ययौ तदा। नन्दिग्रामे जटाम् हित्वा भ्रातृभिः सहितो नघः। रामः सीतामनुप्राप्य राज्यम् पुनरवाप्तवान्। प्रहृष्टमुदितो लोकस्तुष्टः पुष्टः सुधार्मिकः। निरामयो ह्यरोगश्च दुर्भिक्षभयवर्जितः। न पुत्रमरणम् केचिद्रक्ष्यन्ति पुरुषाः क्वचित्। नार्यश्चाविधवा नित्यम् भविष्यन्ति पतिव्रताः। न चाग्निजम् भयम् किञ्चिन्नाप्सु मज्जन्ति जन्तवः। न वातजम् भयम् किञ्चिन्नापि ज्वरकृतम् तथा। न चापि क्षुद्भयम् तत्र न तस्करभयम् तथा। नगराणि च राष्ट्राणि धनधान्ययुतानि च। नित्यम् प्रमुदिताः सर्वे यथा कृतयुगे तथा। अश्वमेधशतैरिष्ट्वा तथा बहु सुवर्णकैः। गवाम् कोट्ययुतम् दत्त्वा विद्वद्भ्यो विधिपूर्वकम्। असङ्ख्येयम् धनम् दत्त्वा ब्राह्मणेभ्यो महायशाः। राजवंशान् शतगुणान् स्थापयिष्यति राघवः। चातुर्वर्ण्यम् च लोकेऽस्मिन् स्वे स्वे धर्मे नियोक्ष्यति। दशवर्षसहस्राणि दशवर्षशतानि च। रामो राज्यमुपासित्वा ब्रह्मलोकम् प्रयास्यति। इदम् पवित्रम् पापघ्नम् पुण्यम् वेदैश्च संमितम्। यः पठेद्रामचरितम् सर्वपापैः प्रमुच्यते। एतदाख्यानमायुष्यम् पठन् रामायणम् नरः। सपुत्रपौत्रः सगणः प्रेत्य स्वर्गे महीयते। पठन् द्विजो वा वृषभत्वमीयात् स्यात् क्षत्रियो भूमिपतित्वमीयात्। वणिज्जनः पण्यफलत्वमीयात् जनश्च शूद्रोऽपि महत्त्वमीयात्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे प्रथमः सर्गः।